नमस्काराः सुहृदः विविधैः अंतरायैः संजातस्य दीर्घकालिकान्तरालस्य पश्चात् सिद्धान्तकौमुद्याः तिङन्तप्रकरणपाठे पुनः एकवारं वयं संगच्छामहे। विगतेषु ऊनविंशाधिकशतद्वयपाठेषु भ्वादिप्रकरणस्य सम्पूर्णा व्याख्या अस्माभिः श्रुता। अद्य विंशत्यधिकद्विशततमे पाठे अदादिप्रकरणं प्रारभ्यते। तत्र प्रथमो धातुः वर्तते अदभक्षणे इति धातुः। अतएव अस्य गणस्य नाम वर्तते अदादिः। अद आदिः येषां ते अदादयः धातवः। अयम् अदधातुः परस्मैपदी वर्तते। यतो हि नायम् अनुदात्तेत् नापि ङित् न स्वरितेत् नापि ङित्। तस्मात् अस्य आत्मनेपदं नास्ति, किन्तु शेषात् कर्तरि परस्मैपदम् इत्यनेन परस्मैपदं भवति। यथा अयम् अदभक्षणे धातुः परस्मैपदी वर्तते, तथैव अग्रिमः हन धातुः अपि हनहिंसागत्योः अग्रे आगमिष्यति, सोऽपि परस्मैपदी वर्तते। अतः उक्तं द्वौ परस्मैपदिनौ। कौ द्वौ? प्रथमः अदभक्षणे, द्वितीयः हनहिंसागत्योः। एतौ द्वावपि धातु परस्मैपदिनौ स्तः। भ्वादिगणापेक्षया अदादिगणे विशिष्टं किं भवति? सार्वधातुकेषु चतुर्ष्वपि लकारेषु कर्तरि शप् इति सूत्रेण विहितस्य शपः अदादौ लुग् भवति। तदर्थं सूत्रम् उपन्यस्यते अधिप्रभृतिभ्यः शपः। सूत्रेऽस्मिन् पदद्वयं वर्तते। अधिप्रभृतिभ्यः इति एकं, शपः इति द्वितीयम्। अधिप्रभृतिभ्यः इत्यत्र पंचमी बहुवचनं, शपः इत्यत्र षष्ठ्या एकवचनं वर्तते। लुक् इति पदम् अत्र अनुवृत्तं भवति। कुतः? ण्यक्षत्रियार्षयितो लुगणियोः इति सूत्रात् लुक् इति पदम् आगच्छति। तेन अस्य सूत्रस्य अर्थो भवति अधिप्रभृतिभ्यः अर्थात् अदादिभ्यः धातुभ्यः परस्य शपो लुक् स्यात्। कर्तरि लकारे सति यः शप् प्रत्ययः विहितः कर्तरि शप् इति सूत्रेण, तस्य शपः अदादिगणे लुक् भवति। शपः लुगनन्तरं धातुः, तस्मात् परः तिङ् प्रत्ययः। एकः धातुः, अपरः तिङ् प्रत्ययः। एतौ द्वावेव अवशिष्येते। तयोर्योगेन रूपं सिद्ध्यति। यथा भक्षणार्थकात् अदधातोः वर्तमाने काले लटि लकारे लटः स्थाने प्रथम पुरुषैक वचने
परस्मैपदे तिबादेशे अनुबंधलोपे अद ति इत्यत्र तिपः सार्वधातुकत्वात् तिंशित् सार्वधातुकम् इति सूत्रेण सार्वधातुकसंज्ञायां सत्यां कर्तरि शप् इति सूत्रेण धातोः तिपश्च मध्ये शप् विकरणो भवति तस्य शपः अधिप्रभृतिभ्यः शपः इति सूत्रेण लुक् जायते। लुक् शब्देन लोपो भवति। शपो लुकि किम् अवशिष्टम् अद् ति। अद् इति धातुः ति इति प्रत्ययः। दकारस्य तकारे परे चर्त्वं भवति खरि च दकारस्य चर्त्वं तकारः तेन रूपं जातम् अत्ति सम्मेलने अत्ति इति रूपम्। अत्ति अर्थात् खादति भक्षयति। एवमेव द्विवचने लटः स्थाने तसादेशे तत्रापि शपि शपः लुकि दकारस्य चर्त्वे अत्तस् सकारस्य ऋत्वे विसर्गे अत्तः इति रूपम्। बहुवचने झौ झेः झकारस्य झोन्तः इति अन्तादेशे शपि शपः लुकि अद् अन्ति सम्मेलने अदन्ति इति रूपम्। एवं मध्यम पुरुषैक वचने अत्सि द्विवचने अत्थः बहुवचने अत्थ। उत्तम पुरुषे अद्मि अद्वः अद्मः इति लटि रूपाणि सिद्ध्यन्ति। एक बारं सर्वाणि रूपाणि वक्तव्यानि। अत्ति अत्तः अदन्ति अत्सि अत्थः अत्थ अद्मि अद्वः अद्मः। लटि रूपाणि उक्तानि। अग्रे लिटि परोक्ष लिट् इति सूत्रेण परोक्षा नद्यतन भूते अर्थे लिट् लकारो जायते। लिटि लकारे अधः धातोः स्थाने घस्लि इति लृदित् आदेशो भवति। तदर्थं सूत्रमस्ति लिट्यन्यतरस्याम्। अत्रापि सूत्रे पदद्वयं वर्तते। लिटि इति एकम् अन्यतरस्याम् इति द्वितीयम्। लिटि इति सप्तम्येकवचनान्तम् अन्यतरस्याम् इति विकल्पार्थकम्। अत्र अनुवृत्तयः सन्ति। केषाम्? अधः। अधः अनुवृत्तिः कुतः वर्तते? अधो जग्धिर्ल्यप्ति किति इति सूत्रात्। अधः इति षष्ठ्यन्तस्य पदस्य अनुवृत्तिरस्ति। किञ्च घस्लि इति पदस्य अनुवृत्तिरस्ति। कुतः? लुङ् सनोर् घस्लि। अस्मिन् सूत्रे घस्लि इति पदं वर्तते। प्रथमैकवचनान्तं विभक्तिः लुप्ता वर्तते। तस्याः अनुवृत्तिरस्ति। तेन अर्थो जायते अधो घस्लि इति आदेशः स्यात्। अधः स्थाने घस्लि इति आदेशो भवति। कुत्र भवति? लिटि लकारे भवति। अन्यतरस्यां विकल्पेन भवति। लुङ् घस्लि इति सूत्रेण अधः स्थाने घस्लादेशः लुङि लकारे शनि च प्रत्यये परे नित्यं भवति। अनेन सूत्रेण लिटि लकारे विकल्पेन भवति। तर्हि लिट्यन्यतरस्याम् इति सूत्रस्य अर्थः उक्तः घस्लि अधो घस्लि वा स्यात् लिटि। सूत्रस्य अर्थः स्पष्टः सञ्जातः। इदानीं प्रयोगः साधनीयः। अध धातोः
लिटि लकारे प्रथम पुरुषैक वचने तिबादेशे लिट्यन्यतरस्याम इति सूत्रेण अधः स्थाने विकल्पेन घस्लादेशे तत्र लृ इत्यस्य इत्संज्ञा वर्तते। इत्वे लृ इति शब्दस्य लोपो भवति। अवशिष्टं घस् इति घस्ति तेः स्थाने णलादेशे अनुबन्धलोपे घस् अ धातुर्द्वित्वे लिटि धातोरनभ्यासस्य घस् घस् अ पूर्वस्य अभ्यास संज्ञायां हलादिशेषे घ घस् अ घकारस्य कुहोश्चुः इति चुत्वं घकारस्य स्थाने चुत्वं झकारः वर्गचतुर्थस्य वर्गचतुर्थः झकारस्य स्थाने अभ्यासे चर्च इति जस्त्वेन जकारः ज घस् अ णलः णित्वात् घसः उपधायाः अकारस्य अत उपधायाः इति वृद्धिः अकारस्य वृद्धिः आकारः ज घास अ सम्मेलने जघास प्रथम पुरुषैक वचने रूपम सिद्ध्यति। अग्रे द्विवचने लिटः स्थाने तसादेशे तसः स्थाने अतुषादेशे धातोः अधः स्थाने घस्लादेशे अनुबन्धलोपे घस् इत्यस्य द्वित्वे अभ्यास कार्ये अभ्यासे घकारस्य चुत्वे झकारे झकारस्य जस्त्वे जकारे ज घस् अतुस् इत्यस्याम् अवस्थायाम् किं भवति? सूत्रं पूर्वम् उक्तमस्ति। किम् उक्तमस्ति? गम हन जन खन घसाम लोपः किञ्त्यननि। अनेन सूत्रेण अजादौ किति ङिति प्रत्यये परतः गमादीनां धातूनाम् उपधायाः अकारस्य लोपो भवति। न तु अङि अनङि इति निषेधः अङि तु न भवति। अङ् अपि ङित् अस्ति अजादिरपि अस्ति अतः तत्र लोपनिवृत्त्यर्थम् अनङि इति उक्तम्। अत्र अतुष् इति प्रत्ययः अस्ति अयम् अजादिः अस्ति किञ्च कित् वर्तते असंयोगाल् लिट् कित्। अजादौ किति अतुसि प्रत्यये परतः घश धातोः उपधाभूतस्य अकारस्य लोपो विधीयते। अकार लोपे कृते किं रूपं जातं? जघ स अतुस्। घकारात् परः अस्ति सकारः तस्मिन् सकारे परे घकारस्य चर्त्वं विधीयते। घकारस्य चर्त्वं ककारः जक् स अतुष् इति जातम्। अत्र आशंकितुं शक्यते यत् चर्त्वं कथं जातं। चर्त्वं भवति खरि परे खर वर्तते सकारः तस्मिन् परे घकारस्य चर्त्वं कृतं किन्तु यस्य उपधाभूतस्य अकारस्य लोपः कृतः गमहन जन इति सूत्रेण स लोपः अजादेशः। अचः अकारस्य स्थाने आदेशः लोपः लोपरूपादेशः। अजादेशः स्थानिवद् भवति केन सूत्रेण? अचः परस्मिन् पूर्वविधौ अजादेशः स्थानिवत् स्यात्। स्थानीभूतात् अचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। स्थानीभूतः अचकः अकारः तस्मात् स्थानीभूतात् अकारात् पूर्वत्वेन दृष्टः कः? घकारः।
तस्य घकारस्य चर्त्वं विधातव्यमस्ति। तस्मिन् विधौ यः अकारलोपरूपः आदेशः अजादेशः तस्य स्थानिबद्ध भावो भविष्यति। स्थानिबद्ध भावे कृते चर्त्वं कथं भविष्यति? अनेन तु सूत्रेण अभावातिदेशो विधीयते। भावातिदेशोपि भवति अभावातिदेशोपि भवति। अर्थात स्थानिनि सति यद् भवति तत् आदेशे अपि भवतु। स्थानिनि सति यन् न भवति तत् आदेशेपि न भवतु। स्थानिनि अकारे सति यद् न भवितुम् अर्हति तत् किं? चर्त्वं। तत् चर्त्वं स्थानिबद्ध भावेन अकारलोपे सत्यपि न भवितुम् अर्हति। कथं चर्त्वम् उक्तम् इति प्रश्नः कर्तुं शक्यते। तस्य प्रश्नस्य समाधानं किम्? उत्तरं किम्? निषेधो वर्तते अग्रिमेण सूत्रेण। न पदान्तद्विर्वचन वरे यलोप स्वर सवर्णानुस्वार दीर्घ जस् चर विधिषु चर विधौ चर्त्व विधौ अजादेशो न स्थानिबद्ध। पदस्य चर्मावयवे कार्ये कर्तव्ये दुर्वचनादौ च कर्तव्ये अजादेशो स्थानिबद्ध न भवति। तत्र चर्त्वं विधातव्यमस्ति। तस्मिन् चर्त्व विधौ स्थानिबद्ध भावो निषिध्यते। अतः स्थानिबद्ध भावस्य अभावात् खर परः वर्तते सकारः। तस्मिन् परे तदव्यवहित पूर्वस्य घकारस्य भवति चर्त्वं। चर्त्वेन ककारः। एवं च किं रूपं जातं? जक् स अतुस्। ककारात् परः यः सकारः तस्य सकारस्य षत्वं मूर्धन्यादेशो भवति। केन सूत्रेण भवति? अत्र तु आदेशप्रत्यययोः इति सूत्रं न प्रवर्तते। यतो हि सकारः नास्ति आदेशरूपः नापि प्रत्ययावयवरूपः। तर्हि केन सूत्रेण भविष्यति? शासि वसि घसीनां च आगतम् अस्ति पूर्वं सूत्रं। शासधातोः वसधातोः घसधातोश्च सकारस्य इणकुभ्यां परस्य मूर्धन्यादेशो भवति। अत्र ककारात् कवर्गात् परः घषधातोः अवयवः सकारो वर्तते। तस्य सकारस्य मूर्धन्यादेशो भवति। तदनन्तरं क श अनयोः योगे क्ष इति रूपं जायते। किं रूपं जातं? जक्ष अतुस्। सम्मेलने जक्षतुस् सकारस्य ऋत्वे विसर्गे जक्षतुः इति रूपं सिद्धम्। एवमेव बहुवचने झेः उसादेशे तत्रापि इयमेव प्रक्रिया। तत्र रूपं सिद्ध्यति जक्षतुः जक्षुः। द्विवचने जक्षतुः बहुवचने जक्षुः। एवं च प्रथमपुरुषे त्रिषु वचनेषु रूपाणि जातानि जघास जक्षतुः जक्षुः। चर्तु विषये अत्र पंक्तिः लिखिता वर्तते। गमहन इति उपधालोपः। तस्य उपधालोपस्य अल्लोपस्य चर विधिं प्रति स्थानिबद्ध भाव निषेधात्। न पदान्ते इति सूत्रेण घस्य चर्त्वं। घस्य चर्त्वं ककारः। शासि बसि इति षत्वं। ककारात् परस्य सकारस्य शासि बसि घसीनां च इति षत्वं। रूपं सिद्धं जक्षतुः जक्षुः इति। अग्रे मध्यम पुरुषैकवचने सिपि सिपः स्थाने थलादेशे अनुबन्धलोपे अधातोः स्थाने घसादेशे
द्वित्वे अभ्यास कार्ये किम रूपम जातम जघस थ। अत्र घस धातु अनिट वर्तते। कारिकायां पठितः वर्तते अयं धातुः। स्मर्यते कुत्रास्ति अस्य पाठः? अनिट कारिकासु घस धातुः पठितः अस्ति। त्वेष तुष द्विष दुष पुष्य पिष शिष शुष शिष श्लिष्यतयो घसिः। अन्ते वर्तते घसिः। अयमेव घस धातुः। अग्रे वसतिः वसतिर्दहदिः दुहो नहमिः रुहलिः बहिस्तथा। सकारान्तेषु द्वावेव धातु अनुदात्तौ स्तः। एकः घस धातुः अपरः वस धातुः। अयं धातुः अनुदात्तेत वर्तते। तस्मात् थलः आर्धातुकस्य बलादेः इति प्राप्तस्य इडागमस्य एकाच उपदेशेनुदात्तात् इत्यनेन निषेधो जायते। निषेधे कृते किं भवति? क्रादिनियमेन नित्यम इडागमो भवति। नित्यम कथं भवति? अयं तु अकारवान् धातुः अस्ति। अतः उपदेशे त्वतः इत्यनेन इडागमस्य निषेधे तम निषेधं बाधित्वा ऋडितो भारद्वाजस्य इत्यनेन भारद्वाज नियमेन इड विकल्पः स्यात् इति आशंकितुं शक्यते। परन्तु अत्र भारद्वाज नियमो न प्रवर्तते। कुतो न प्रवर्तते? यतो हि अत्र उपदेशे त्वतः इत्यनेन निषेधस्य प्राप्तिरेव नास्ति। कुतः? अचस्तास्वत् थल्यनिटो नित्यम इत्यत्र तास्वत् इति पदं वर्तते। तासातुल्यं तास्वत्। यथा तासी इडागमो न भवति तथैव थलोपि इडागमो न भवति। अनेन किम् आयाति? यस्य धातोः प्रयोगः तासौ प्रत्यये भवति तत्र च इडागम निषेधः अस्ति। तस्यैव धातोः थलि इडागम निषेधो भवति। तो अयं घस धातुः तासौ अस्ति नास्ति। लिटि भवति घस्लादेशः, लुङि भवति घस्लादेशः, लुटि तु घस्लादेशो नास्ति। अतः घस धातोः तासौ प्रयोग एव नास्ति। कुतः तासौ इडागम निषेधः? यस्य तासौ इडागम निषेधः तस्यैव लिटि थलि इडागमः निषिध्यते। अस्य घस धातोः तासौ अभावात् उपदेशे त्वतः इति सूत्रेण इडागम निषेधो नैव प्राप्तः। यदा निषेध एव न प्राप्तः तदा भारद्वाज नियमः कथं प्रवर्तेत? यत्र अचस्तास्वत् इति सूत्रेण उपदेशे त्वतः इति सूत्रेण च इडागम निषेधः प्राप्तः तत्रैव भारद्वाज नियमः प्रवर्तते। अत्र भारद्वाज नियमो न प्रवर्तते। अतः क्रादि नियमेन नित्यमेव इडागमो भवति थल्यपि। तेन थलि जघसिथ इति रूपम्। अग्रे मध्यम पुरुषे त्रिषु वचनेषु रूपाणि वक्तव्यानि। एक वचने जघसित, द्विवचने जक्षथुः। यथा जक्षतुः तथैव जक्षतुः। बहुवचने जक्ष। उत्तम पुरुषे जघास जघस, जक्षिव जक्षिम। रादिनियमेन नित्यम इडागमो भवति। एवं घस्लादेश पक्षे लिटि लकारे रूपाणि उक्तानि। घस्लादेशो विकल्पे न भवति। घस्लादेशाभावे अध धातोः रूपाणि भवन्ति। अध धातोः लिटि, लिटः स्थाने तिपि, तिपः स्थाने णलि, अद इत्यस्य द्वित्वे अद अद अ हलादि शेषे अ अद अ अत आदेः इति अभ्यासे अकारस्य दीर्घः आ अद अ, आकारस्य अकारस्य च सवर्ण दीर्घः आद अ।
आद इत्यत्र प्रत्यययोगेन रूपाणि सिद्ध्यन्ति आद आदतुः आदुः आदिथ अत्रापि अदधातुः अकारवान् वर्तते अस्य तु तासौ प्रयोगः अस्ति अदधातोः अत्ता तत्र तासौ अनिट् वर्तते अयं धातुः अतः क्रादिनियमेन प्राप्तस्य इडागमस्य उपदेशे त्वतः इति सूत्रेण निषेधः प्राप्तः तं बाधित्वा ऋडितो भारद्वाजस्य इति भारद्वाजनियमेन इड् विकल्पः प्राप्तो भविष्यति परन्तु तं प्राप्तम् इड् विकल्पं बाधित्वा नित्यमेव इडागमो भवति केन सूत्रेण स्मर्यताम् इडत्यर्तिव्ययतीनाम् इड अत्ति अर्ति व्ययति एतेषां धातूनाम् इट् नित्यं भवति तेन थलः नित्यम् इडागमे एकमेव रूपं किम् आदिथ अग्रे आदथुः आद आद आदिव आदिम बमयोस्तु क्रादिनियमेन नित्यम् इडागमः तो एवं च घस्लादेश पक्षेपि लिटि लकारे रूपाणि उक्तानि घस्लादेशा भावेपि आद आदतुः आदुः आदिथ आदथुः आद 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 आदिव आदिम आदिम इति रूपाणि उक्तानि लुटि लकारे तु कश्चन विशेषो नास्ति अधातोः लुटि लुटः स्थाने तिपि शपं बाधित्वा तासि प्रत्यये अद तास ति ते स्थाने डादेशे डित्वा तासः टेः आसः लोपे अद त आ दकारस्य चर्त्वे रूपं सिद्ध्यति अत्ता अत्ता अत्तारु अत्तारः अत्तासि अत्तास्तः अत्तास्थ अत्तास्मि अत्तास्वः अत्तास्मः एवं लृटि अपि कश्चन विशेषो नास्ति अत्स्यति अत्स्यतः अत्स्यन्ति अत्स्यसि अत्स्यथः अत्स्यथ अत्स्यामि अत्स्यावः अत्स्यामः भवतु अद्य अत्रैव पाठविरामः। ओम शांति शांति शांति।